एकोनविंशः सर्गः तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता भूषणोत्तमभूषितं ततो दृष्ट्वैव वै देही रावणं राक्षसाधिपम् प्रावेपतवरारोहा प्रवाते कदलीयता ऊरुभ्यामुदरं छाद्य बाहुभ्यां च पयोधरौ उपविष्टा विशालाक्षी रुदती वरवर्णिनी दशग्रीवस्तु वैदेही रक्षितां राक्षसी गणैः ददर्शदीनां दुःखार्तां नावं सन्नामि वार्णवे असंवृतायामासीनां धरण्यां संशितव्रतां छिन्नां प्रपतितां भूमौ शाखामि वनस्पतेः मलमण्डनदिग्धाङ्गीं मण्डनार्हामण्डनां मृणालीपङ्कदिग्धेव विभाति न विभाति च समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैः यान्तीमिव मनोरथैः शुष्यन्तीं मृदतीमेकां ध्यानशोकपरायणाम् दुःखस्यान्तमपश्यन्ती रामां राममनुव्रतां चेष्टमानामथा मिष्टां पन्नगेन्द्रवधूमिव धूप्यमानां ग्रहेणेव रोहिणीतूनां वृत्तशीले कुले जाताम् आचारवति धार्मिके पुनः संस्कारमापन्नां जातामिव च दुष्कुले सन्नामिव श्रद्धामिव विमानितां प्रज्ञामिव परीक्षीणाम् आशां प्रतिहतामिव आयतीमिव विध्वस्ताम् आज्ञां प्रतिहतामिव दीप्तामिव दिशं काले पूजामपहतामिव पौरमासीमिव निशां तमोग्रस्तेन्दुमण्डनां पद्मिनीमिव विध्वस्तां हतशूरां च मुमिव प्रभामिव तमोध्वस्ताम् उपक्षीणामि वापगां वेदीमिव वा परामृष्टां शान्तामग्निशिखामिव उत्कृष्टपर्णकमलां वित्रासितविहङ्गमां हस्तिहस्तपरामृष्टाम् आकुलामिव पद्मिनीं पतिशोकातुरां शुष्कां नदीं विश्रावितामिव परयामृजयाहीनां कृष्णपक्षे निशामि सुकुमानीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामि वोष्णेन मृणानीमचिरोद्धृतां गृहीतामालितां स्तम्भे यूथपेन विनाकृतां कृतां निःश्वसन्तीं सुदुःखार्तां गजराज एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया वनराज्ञामहीमिव उपवासेन शोकेन ध्यानेन च भयेन च परिक्षीणां कृशां नीनाम् अल्पाहारां तपोधनाम् आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवं समीक्षमाणां रुदतीमनिन्दिताम् सुपक्ष्मतां रायतशुक्ललोचना अनुव्रतां राममतीव मैथिलीं प्रलोभयामासवधाय रावणः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे एकोनविंशः सर्गः जानकीकान्तस्मरणं जय जय राम राम जय